वीरुद्र उवाच त्वं हि ब्रह्म परं ज्योतिः गूढं ब्रह्मणि वाङ्मये यं पश्यन्ति अमलात्मान आकाशमिव केवलं नाभिर्नभोग्निर्मुखमम्बुरेतो द्यौशीर्षमाशाश्रुतिरङ्घ्रिरुर्वी चन्द्रो मनो यस्य दृगर्क आत्मा अहं समुद्रो जठरं भुजेन्द्रः रोमाणि यस्य उषधयोऽम्बुवाहाः केशा विरिञ्चो धिषणा विसर्गः प्रजापतिः हृदयं यस्य धर्मः स वै भवान् पुरुषो लोककल्पः तवावतारोऽयमखुण्टधामन् धर्मस्य गुप्त्यै जगतो भवाय वयं च सर्वे भवतानुभाविता विभावयामो भुवनानि सप्त त्वमेक आद्यः पुरुषो अद्वितीयः तुर्यस्वदृग्हेतुरहेतुरीशः प्रतीयसेथापि यथा विकारं स्वमायया सर्वगुणप्रसिद्ध्यै यथैव सूर्यः पिहितश्छायया स्वयां छायां च रूपाणि च सञ्चकास्ति एवं गुणेनापि हितो गुणांस्त्वम् आत्मप्रदीपो गुणिनश्च भूमन् यन्मायामोहितधियः पुत्रदारगृहादिषु उन्मज्जन्ति निमज्जन्ति प्रसक्ता वृजिनार्णवे देवदत्तम् इमं लब्ध्वा नृलोकम् अजितेन्द्रियः यो नाद्रियेत त्वत्पादौ स शोच्यो ह्यात्मवञ्चकः यस्त्वाम् विसृजते मर्त्य आत्मानम् प्रियमीश्वरम् विपर्ययेन्द्रियार्थार्थम् विषमत्ति अमृतम् त्यजन् अहम् ब्रह्माथ विबुधा मुनयश्चामलाशयाः सर्वात्मना प्रपन्नास्त्वाम् आत्मानम् प्रेष्ठमीश्वरम् तम् त्वा जगत्स्थित्युदयान्तहेतुम् समम् प्रशान्तम् सुहृदात्मदैवम् अनन्यमेकम् जगदात्मकेतम् भवापवर्गाय भजामदेवम्